चरकसंहिता सूत्रस्थानं दशमोऽध्यायः। महाचतुष्पादोऽध्यायः। अथातो महाचतुष्पादमध्यायं व्याख्यास्यामः इति स्माह भगवान् आत्रेयः। चतुष्पादं षोडशकलं भेषजमिति भिषजो भाषन्ते। यदुक्तं पूर्वाध्याये षोडशगुणमिति तद्भेषजं युक्तियुक्तमलमारोग्याय इति भगवान् पुनर्वसुरात्रेयः। नेति मैत्रेयः किं कारणं दृश्यन्ते ह्यातुराः केचिदुपकरणवन्तश्च परिचारकसम्पन्नाश्चात्मवन्तश्च कुशलैश्च भिषग्भिरनुष्ठिताः समुत्तिष्ठमानाः तथा युक्ताश्चापरे म्रियमाणाः। तस्माद्भेषजमकिञ्चित्करं भवति तद्यथा श्वभ्रे सरसि च प्रसिक्तमल्पमुदकं नद्यां वा स्यन्दमानायां पांसुधाने वा पांसुमुष्टिः प्रकीर्ण इति। तथापरे दृश्यन्ते अनुपकरणाश्च अपरिचारकाश्च अनात्मवन्तश्च अकुशलैश्च भिषग्भिरनुष्ठिताः समुत्तिष्ठमानाः तथा युक्ता म्रियमाणाश्चापरे। यतश्च प्रतिकुर्वन् सिद्ध्यति प्रतिकुर्वन् म्रियते अप्रतिकुर्वन् सिद्ध्यति अप्रतिकुर्वन् म्रियते। ततश्चिन्त्यते भेषजमभेषजेन अवशिष्टम् इति। मैत्रेय मिथ्याचिन्त्यत इति आत्रेयः किं कारणं ये ह्यातुराः षोडशगुणसमुदितेन अनेन भेषजेनोपपद्यमाना म्रियन्त इति उक्तं तदनुपपन्नं। न हि भेषजसाध्यानां व्याधीनां भेषजमकारणं भवति। ये पुनरातुराः केवलाद्भेषजादृते समुत्तिष्ठन्ते न तेषां सम्पूर्णभेषजोपपादनाय समुत्थानविशेषो नास्ति। यथा हि पतितं पुरुषं समर्थमुत्थानायोत्थापयन् पुरुषो बलमस्योपादध्यात् स क्षिप्रतरमपरिक्लिष्ट एवोत्तिष्ठेत्। तद्वत् सम्पूर्णभेषजोपलम्भादातुराः ये चातुराः केवलाद्भेषजादपि म्रियन्ते न च सर्व एव ते भेषजोपपन्नाः समुत्तिष्ठेरन्। न हि सर्वे व्याधयो भवन्ति उपायसाध्याः न च उपायसाध्यानां व्याधीनामनुपायेन सिद्धिरस्ति न च असाध्यानां व्याधीनां भेषजसमुदायोऽयमस्ति। न हि अलं ज्ञानवान् विषङ्मुमूर्षुमातुरमुत्थापयितुं परीक्ष्यकारिणो हि कुशला भवन्ति। यथा हि योगज्ञोऽभ्यासनित्य विश्वासो धनुरादायेषु मत्स्यन्नातिविप्रकृष्टे महति काये नापराधवान् भवति सम्पादयति च इष्टकार्यं। तथा भिषक् स्वगुणसम्पन्न उपकरणवान् वीक्ष्य कर्मारभमाणः साध्यरोगमनपराधः सम्पादयति एव आतुरमारोग्येण। तस्मान्न भेषजमभेषजेनावशिष्टं भवति। इदं च नः प्रत्यक्षं यदनातुरेण भेषजेन आतुरं चिकित्सामः क्षाममक्षामेण कृशं च दुर्बलमाप्याययामः स्थूलं मेदस्विनमपतर्पयामः शीतोष्णाभिभूतमुपचरामः शीताभिभूतमुष्णेन न्यूनान् धातून् पूरयामः व्यतिरिक्तान् ह्रासयामः व्याधीन् मूलविपर्ययेणोपचरन्तः सम्यक् प्रकृतौ स्थापयामः। तेषान्नस्तथा कुर्वताम् अयं भेषजसमुदायः
कान्ततमो भवति। भवन्ति चात्र साध्यासाध्यविभागज्ञो ज्ञानपूर्वैचिकित्सकः काले चारभते कर्म यत्तत् साधयति ध्रुवम्। अर्थविद्यायशोहानिमुपक्रोशमसङ्ग्रहं प्राप्नुयान्नियतं वैद्यो यो साध्यं समुपाचरेत्। सुखसाध्यं मतं साध्यं कृच्छ्रसाध्यमथापि च विविधैः चाप्यसाध्यं स्याद्याप्यै यच्चानुपक्रमम्। साध्यानां त्रिविधश्चाल्पमध्यमोत्कृष्टतां प्रति विकल्पो नत्वसाध्यानां नियतानां विकल्पना। हेतवः पूर्वरूपाणि रूपाण्यल्पानि यस्य च न च तुल्यगुणो दूष्यो न दोषः प्रकृतिर्भवेत्। न च कालगुणस्तुल्यो न देशो दुरुपक्रमः गतिरेकानवत्वं च रोगस्योपद्रवो न च। दोषश्चैकः समुत्पत्तौ देहः सर्वौषधक्षमः चतुष्पादोपपत्तिश्च सुखसाध्यस्य लक्षणम्। निमित्तपूर्वरूपाणां मध्यमे बले कालप्रकृतिदूष्याणां सामान्येन्यतमस्य च गर्भिणी वृद्धबालानां नात्युपद्रवपीडितं शस्त्रक्षाराग्निकृत्यानामनवं कृच्छ्रदेशजम्। विद्यादेकपथं रोगं नातिपूर्णचतुष्पदं द्विपथं नातिकालं वा कृच्छ्रसाध्यं द्विदोषजम्। शेषत्वादायुषो याप्यमसाध्यं पथ्यसेवया लब्धाल्पसुखमल्पेन हेतुनाशु प्रवर्तकम्। गम्भीरं बहुधातुस्थं मर्मसन्धिसमाश्रितं नित्यानुशायिनं रोगं दीर्घकालमवस्थितं। विद्याद्विदोषजं तद्वत्प्रत्याख्येयं त्रिदोषजम्। क्रियापथमतिक्रान्तं सर्वमार्गानुसारिणम्। औत्सुक्यारतिसम्मोहकरमिन्द्रियनाशनं दुर्बलस्य सुसंवृद्धं व्याधिं सारिष्टमेव च। भिषजाप्राक्परीक्षैवं विकाराणां स्वलक्षणं पश्चात्कर्मसमारम्भः कार्यः साध्येषु धीमता। साध्यासाध्यविभागज्ञो यः सम्यक् प्रतिपत्तिमान् न स मैत्रेयतुल्यानां मिथ्याबुद्धिं प्रकल्पयेत्। तत्र श्लोकौ इहौषधं पादगुणाः प्रभवो भेषजाश्रयः आत्रेयमैत्रेयमतिद्वैविध्यनिश्चयः चतुर्विधविकल्पाश्च व्याधयः स्वस्वलक्षणाः उक्ता महाचतुष्पादे येष्वायत्तं भिषग्जितम्। इत्यग्निवेशकृते तन्त्रे चरकप्रतिसंस्कृते श्लोकस्थाने महाचतुष्पादो नाम 10मोऽध्यायः।